सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं उज्जयन्यां महाकालं ओंकारं अमलेश्वरं परल्यां वैद्यनाथं च ढाकिन्यं भीमशंकरं सेतुभंदे तु रामेशं नागेशं दारुकावने वारणश्यां तु विश्वेशं त्रयंबकं गौतमी तटे हिमालये तु केदारं घुष्मेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पाप स्मरणेन विनश्यति एतेषां दर्शनादेवा पातकं नैव तिष्ठति कर्मक्षयो भवेत्तस्य यस्य तुष्टो महेश्वरः ओ